लिब्रे आफीस राइटर मध्ये हेडर फुटर अपि च एंडनोट इत्येतेषां विषये विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम्। अस्मिन् पाठे वयं सञ्चिकायां हेडर कथं योजनीयं, फुटर कथं योजनीयं, हेडर इत्येतत् प्रथमपृष्ठात् कथं निष्कासनीयं, तथा च सञ्चिकायां फुट्नोट अपि च एंडनोट इत्येतानि कथं योजनीयानि इत्यादि विषयान् ज्ञास्यामः। अत्र वयम् उबुन्तु लिनक्स 1004 इत्यस्य अपि च लिब्रे आफीस सूट 334 इत्यस्य उपयोगं कुर्मः। लिब्रे आफीस राइटर मध्ये वयं सञ्चिकायां प्रतिपुटं सङ्ख्यां योजयितुं शक्नुमः। वयम् अस्माकं resumeओड्ट् इति सञ्चिकाम् उद्घाटयामः। फुटर मध्ये पुटसङ्ख्यां योजयितुं भवदीष्टपुटस्योपरि नोत्तव्यम्। अतः वयं सञ्चिकायाः पुटस्योपरि नुदामः। अधुना मेन्यू बार मध्ये इन्सर्ट् इति विकल्पोपरि नुत्वा तत्र फुटर इति विकल्पं चिन्वन्तु। अनन्तरं डिफॉल्ट् इति विकल्पं नुदन्तु। अधुना वयं पुटस्याधः फुटर योजितमस्ति इति द्रष्टुं शक्नुमः। तत्र पुटसङ्ख्यां योजयितुं प्रथमतया इन्सर्ट् विकल्पं चिनुमः। अनन्तरं फील्ड्स् इत्यस्योपरि नुदन्तु। भवन्तः तत्र बहून् फुटर विकल्पान् पश्यन्ति। सञ्चिकायां पुटसङ्ख्यां योजयितुं पेज नम्बर इत्यस्योपरि नुदन्तु। अनुक्षणं वयं फुटर मध्ये 1 इति द्रष्टुं शक्नुमः। पुटसङ्ख्यां विविधशैल्याम् उपयोक्तुं पुटसङ्ख्यायाः उपरि डबल क्लिक कुर्वन्तु। वयं एदित् फील्ड्स् डॉक्युमेंट इति संवादपेटिकां पश्यामः। फॉर्मेट् विकल्पस्याधः A B C इति अप्पर केस मध्ये, A B C इति लोवर केस मध्ये, अरेबिक 1 2 3 इत्यादीः बह्वीः शैलीः पश्यामः। अत्र स्वेच्छानुसारं संख्याशैलीं चेतुं शक्नुवन्ति। वयमत्र रोमन 1 2 3 इति विकल्पं चित्वा OK इति पिञ्जस्योपरि नुदामः। अधुना पश्यन्तु पुटसङ्ख्यायाः शैली परिवर्तिता अस्ति। एवमेव वयं सञ्चिकायां हेडर योजयितुं शक्नुमः। प्रथमतया भवन्तः यत्र हेडर योजयितुमिच्छन्ति तत् पुटस्योपरि नुदन्तु। अधुना इन्सर्ट् विकल्पं चित्वा अनन्तरं हेडर विकल्पं चिन्वन्तु। तत्र डिफॉल्ट् विकल्पं चिन्वन्तु। पुटस्य उपरि हेडर योजितमस्ति इति भवन्तः द्रष्टुं शक्नुवन्ति। हेडर मध्ये दिनाङ्कं योजयितुं क्रमशः इन्सर्ट् इत्यस्य उपरि अपि च फील्ड्स् इत्यस्य उपरि नुदन्तु। तत्र दृश्यमाने मेन्यू बार मध्ये डेट इत्यस्योपरि नुदन्तु। अधुना दिनाङ्कः हेडर मध्ये दृश्यते। तस्योपरि वारद्वयं नोदनेन वयं दिनाङ्कप्रदर्शनार्थं याः सम्भवनीयशैल्यः सन्ति ताः शैलीः द्रष्टुं शक्नुमः। अत्र वयं 31 डिसेम्बर 1999 इति चित्वा OK नुदामः। अधुना मेन्यू बार मध्ये फाइल इत्यस्योपरि नुत्वा तत्र पेज प्रिव्यू विकल्पस्योपरि नुदामः। अधुना सञ्चिकां 50% यावत् बृहत् कुर्मः। अधुना पश्यन्तु पुटस्य उपरि दिनाङ्कः अपि च अधः पुटसङ्ख्या दृश्यते। एवम् एतत् सञ्चिकायाः प्रतिपुटम् अन्वेति। मूलसञ्चिकां प्रति गन्तुं क्लोज़ प्रिव्यू इति पिञ्जं नुदन्तु। वयं हेडर अथवा फुटर मध्ये विद्यमानलेखभागस्य स्पेसिंग् अपि सम्यक् कर्तुं शक्नुमः। अथवा वयं हेडर अथवा फुटर निमित्तं सीमाम् अपि योजयितुं शक्नुमः। मेन्यू बार मध्ये फॉर्मेट् इति विकल्पस्योपरि नुत्वा अनन्तरं पेज इत्यत्र नुदन्तु। संवादपेटिकायां फुटर इति टैब चिन्वन्तु। लेफ्ट मार्जिन इत्यस्य मौल्यं 1 सेंटीमीटर कृत्वा स्पेसिंग् व्यवस्थापयन्तु। फुटर निमित्तं सीमां छायां वा योजयितुं मोरे इति विकल्पस्य उपरि नुत्वा अनन्तरं फुटर कृते किञ्चन मौल्यं निर्धारयन्तु। उदाहरणार्थं फुटर कृते छायाशैलीं योजयितुं वयं कास्ट शैडो टो टॉप राइट इति चित्रकस्योपरि नुदामः। एतत् शैडो स्टाइल इति विकल्पस्य पोजिशन इति टैब इत्यस्य अधः विद्यमानेषु विविधचित्रकेषु अन्यतमं वर्तते। भवन्तः अत्र सीमायाः अपि च छायायाः वर्णं चेतुं शक्नुवन्ति। उपलभ्यमानं प्रत्येकमपि विकल्पं ज्ञातुम् इमां संवादपेटिकाम् अन्विषन्तु। अधुना OK इत्यस्योपरि नुदन्तु। पुनः OK नुत्वा अधुना पश्यन्तु फुटर मध्ये परिणामः दृश्यते। पुरोगमनात् प्राक् अस्माकं सञ्चिकायाम् अपरमेकं पुटं योजयामः। योजयितुं इन्सर्ट् इति अपि च तत्र मैन्युअल् ब्रेक इति नुत्वा तत्र पेज ब्रेक इति विकल्पं चिन्वन्तु। अनन्तरं OK नुदन्तु। पश्यन्तु पुटसङ्ख्या 2 इति दृश्यते। यदि भवन्तः सञ्चिकायाः प्रथमपुटे फुटर
न इच्छन्ति तर्हि कर्सर इत्येतत् प्रथमपुटे स्थापयन्तु। तथा च मेन्यु बार मध्ये फॉर्मेट् इत्यत्र नुत्वा अनन्तरं स्टाइल्स् एण्ड फॉर्मेटिंग इति विकल्पस्योपरि नुदन्तु। इदानीं दृश्यमानायां संवादपेटिकायाम् उपरि पेज स्टाइल्स् इति नाम्न्याः चतुर्थं चित्रकं नुदन्तु। अनन्तरं फर्स्ट पेज इति विकल्पस्योपरि राइट क्लिक कुर्वन्तु। तत्र न्यू इत्यस्योपरि क्लिक कृत्वा ततः ऑर्गनाइजर टैब उपरि नुदन्तु। नेम इत्यत्र स्वेच्छानुसारं शैलीनाम टङ्कयन्तु। वयमत्र न्यू फर्स्ट पेज इति टङ्कयामः। नेक्स्ट स्टाइल इति उत्सर्गरूपेण तथैव स्थापयन्तु। अधुना संवादपेटिकायां फुटर टैब इत्यस्योपरि नुदन्तु। तत्रस्थं फुटर ऑन इति चिह्नकम् उत्सर्गरूपेण यदि अनचेक नास्ति तर्हि अनचेक कुर्वन्तु। अन्ते च ओक पिञ्जं नुदन्तु। वयमधुना स्टाइल्स् एण्ड फॉर्मेटिंग इति संवादपेटिकां प्रति आगतवन्तः स्मः। पश्यन्तु पेज स्टाइल इति विकल्पस्याधः न्यू फर्स्ट पेज इति दृश्यते। अधुना न्यू फर्स्ट पेज इत्यस्योपरि वारद्वयं नुदन्तु। अधुना पश्यन्तु अस्माकं सञ्चिकायां प्रथमपुटं विहाय अन्येषु सर्वेषु अपि पुटेषु फुटर अस्ति। एवं भवन्तः उपलभ्यमानाः सर्वाः अपि शैलीः नवीकर्तुं शक्नुवन्ति तथा च तां सञ्चिकायाः प्रतिपुटम् अन्वयितुं शक्नुवन्ति। अधुना संवादपेटिकामिमं पिदध्मः। अधुना लिब्रियोफिस राइटर मध्ये फुटनोट अपि च एंडनोट इत्येतेषां विषये ज्ञास्यामः। फुटनोट इति उल्लेखसूचीं पुटस्यान्ते दर्शयति। एंडनोट इति तां सञ्चिकायाः अन्ते दर्शयति। उल्लेखस्य आधारः यत्र कर्सर अस्ति तत्र योजितं भवति। भवन्तः आधाराय संख्यां वा चिह्नं वा चेतुं शक्नुवन्ति। विकल्पमिमम् उपयोक्तुं प्रथमं मेन्यु बार मध्ये इन्सर्ट् इति विकल्पं नुदन्तु। अनन्तरं फुटनोट एंडनोट इति विकल्पस्योपरि नुदन्तु। नंबरिंग अपि च टाइप इति शीर्षकयुता काचित् संवादपेटिका दृश्यते। तत्र ऑटोमेटिक कैरेक्टर फुटनोट अपि च एंडनोट इति चिह्नकानि दृश्यन्ते। नंबरिंग इति विकल्पः फुटनोट अपि च एंडनोट एतयोः कृते संख्याप्रकारं चेतुं साहाय्यं करोति। ऑटोमेटिक इति विकल्पः फुटनोट अपि च एंडनोट इत्येतयोः कृते स्वयं क्रमशः संख्यां ददाति। अधुना संवादपेटिकां पिदध्मः। ऑटोमेटिक नंबरिंग इत्यस्य व्यवस्थां परिवर्तयितुं मेन्यु बार मध्ये टूल्स् इति विकल्पं नुदन्तु। अनन्तरं फुटनोट्स् एंडनोट्स् इत्यत्र नुदन्तु। अत्र भवतां कृते ऑटो नंबरिंग अपि च स्टाइल्स् इत्यनयोः कृते ऑटोमेटिक व्यवस्था विद्यते। भवन्तः स्वेच्छानुसारं विकल्पान् चित्वा ओक नुदन्तु। अधुना इन्सर्ट् फुटनोट एंडनोट ऑप्शन इत्यत्र प्रति गच्छामः। कैरेक्टर इति विकल्पः फुटनोट कृते अक्षरं चिह्नं वा निश्चिनोति। एतत् संख्या भवितुमर्हति अथवा अक्षरमपि भवितुमर्हति। विशिष्टाक्षरं योजयितुम् अक्षरस्थानात् अधः विद्यमानं पिञ्जं नुदन्तु। अत्र भवन्तः भवदीप्सित विशिष्टाक्षरं चित्वा ओक नुदन्तु। टाइप इति विकल्पस्याधः फुटनोट अथवा एंडनोट इति चिन्वन्तु। अत्र वयं नंबरिंग इत्यस्याधः ऑटोमेटिक इति अपि च टाइप इत्यस्याधः फुटनोट इति चिनुमः। अधुना ओक पिञ्जस्योपरि नुदन्तु। पश्यन्तु फुटनोट इति पुटस्य अधः संख्यया सह दृश्यते। भवन्तः दिस् इस् द एंड ऑफ फर्स्ट पेज इति तत्र लेखितुं शक्नुवन्ति। अनन्तरं कीलफलके एंटर कीलं नुदन्तु। भवन्तः भवदीप्सित फुटनोट इतीदं लेखेन सह पुटस्याधः द्रष्टुं शक्नुवन्ति। एवमेव भवन्तः सञ्चिकायाः अन्ते एंडनोट अपि योजयितुं शक्नुवन्ति। एवं च वयम् अस्य पाठस्यान्तं प्राप्तवन्तः। सारांशरूपेण वयमत्र सञ्चिकायां हेडर कथं योजनीयं, फुटर कथं योजनीयं, प्रथमपुटात् हेडर कथं निष्कासनीयं, सञ्चिकायां फुटनोट अपि च एंडनोट कथं योजनीयम् इत्यादि विषयान् ज्ञातवन्तः। अभ्यासाः। practice.odt इति सञ्चिकाम् उद्घाटयन्तु। सञ्चिकायां हेडर अपि च फुटर योजयन्तु। हेडर मध्ये ऑथर इति नाम योजयन्तु। फुटर मध्ये पेज काउंट योजयन्तु। पेज एंड्स् इति किञ्चन एंडनोट स्थापयन्तु। सञ्चिकायाः प्रथमपुटात् हेडर निष्कासयन्तु। अधस्थे लिंक मध्ये विद्यमानं वीडियो स्पोकेन ट्यूटोरियल इत्यस्य सारांशं वदति। यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि इदम् अवचित्य पश्यन्तु।
अयं प्रकल्पः ट्युटोरियल् उपयुज्य कार्यशालां चालयति। ये ऑनलाइन परीक्षायाम् उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि ददाति। अधिकं ज्ञातुं contact@spoken-tutorial.org इति अणुसङ्केताय लिखन्तु। स्पोकन ट्युटोरियल प्रकल्पः टाक् टु अ टीचर इति प्रकल्पस्य भागः अस्ति। प्रकल्पमिमं राष्ट्रियसाक्षरता मिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थितवती अस्ति। अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु। पाठस्यास्य अनुवादकः प्रवाचकश्च IIT बाम्बेतः वासुदेवः। धन्यवादः।